गणपति गुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवन विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदा निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषा यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य संगते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमि मायसलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्ने ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वति स्योना पृथिवी भवा नृक्षरा निवेशनी यच्छा न शर्म सप्रथा क्षेत्रस्य पतिना वयगुं हिते नेव जयामसि गामस्पं पोषयित्वा सनो मृडाति दृशे ॐ अधिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः ॐ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्ये नमिष्टा पूर्ते सगुं सुजेथा मयं च पुनः कण्वग्स्त्वा पितरं युवानमन्वातागुं सेत्पयितन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोश्चत्रे स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चवसर्त प्रजा तदस्मासु द्रविनन्धेहि चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथा शार्याते अपि बस्सु तस्य
तव प्रणीती तव शूरशर्मन्ना विवासन्ति कवयः सुयज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवशुक्राय भानवे भरद्वम् हव्यं मतिं चाग्नये सुपूतम् यो दैव्यानि मानुषा जनोगुंषि अन्तर्विश्वानि विद्मना जिगाति इन्द्राणि मासु नारिषु सुपत्नी महमश्रवम् न ह्यस्य अपरं च न जरसामरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः प्रजापते नत्वदेतान्यन्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयज्ञस्यामपतयोरयीणाम् इमय्यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आह् कविशस्ता वहन्ते न राजन् हविषामादयस्व ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृद्धः सखा कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमे दशनन्मातरं पुनः पितरं च प्रयान्सुवः यत्ते देवे निरृतिराबबन्धदामग्रीवास्वविचर्त्यम् इदं ते तद्विश्याम्यायुषो न मध्यादथ जीवः पितुमद्धि प्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय राघवे नमः ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजा यथाः ब्रह्मा देवानां पदवेः कवीनां ऋषिर्विप्राणां महिषो मृगाणाम् श्येनो गृध्रा नागस्वधिर्वना नागुं सोमः पवित्रमत्येतिरेभन्ने सचित्रचित्रं चितयं तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं व्रजिं पूर्वीरं बृहन्तं चन्द्र चन्द्राभिर्गृणते युवस्व ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः